ॐ श्रीमात्रे नमः ॐ श्री वाराहीदेव्यै नमः अतिशीघ्रङ्ग वाराही अनुग्रहं लभ्ये श्रीवाराही अनुग्रहाष्टकम् ईश्वर उवाच मातर्जगद्रजननाटकसूत्रधारास् त्वद्रूपमाकलयितुं परमार्दतोऽयम् ईशोऽप्यमीश्वरपदं समुपैति तादृक् कोण्यस्तवं किमिव तावकमाददातो नामानि किन्तु गृणतस्तवलोकतुण्डे नाडम्बरं सृशति दण्डधरस्य दंड़ दण्डः यल् म्भितभवाम्बुनिधीर्यतोऽयं त्वन्नाम संसृतिरियं ननु न स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयां नन्दोदयात्समुदितः स्फुटरो महर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेर्धमिति पूरयथाद्धयालो इन्द्रेन्दुमौलिविधिकेशवमौलिरत्ना रोचिश्च योज्वलितपादसरोजयुग्मे चेतो न तो मम सदा प्रतिबिम्बिता त्वम् भूया भवानि भवनाशिनि भावये त्वां लीलोद्रुतक्षितितलस्य वराहमूर्तेहमूर्तिर किलार्थखरी त्वमेव प्रालेयरश्मिशुकलोलसितावतं त्वं देवि वामतनुभा वामम्बतप्तकनकोज्ज्वलकान्तिमन्तेर्ये चिन्तयन्ति युवतीतनुमागलान्तां चिक्रायुधां त्रिनयनां वरपोतृवक्त्रा

किं दुर्लभं त्वयि विधानुवदर्चितायां किं दुर्लभं त्वयि सकृत्स्मृतिमागतायां किं दुर्लभं त्वयि कृतस्तुतिवादपुंसाम् इति श्री వారాహ్యానుగ్రహాష్టకం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ వారాహి దేవ్యై నమహాని కామెంట్ చేయండి